उमासहस्रं पञ्चमस्तबकम्। श्रीकण्ठचर्चामिव कल्पयन्त्यो मुहुः कपोलेषु सखीजनस्य श्रीकण्ठकान्ताः हसिताङ्कुराणां श्रीमन्ति कुर्वन्तु जगन्ति भासः। कीर्तिर्वलक्षा कुसुमायुधस्य स्वर्णाद्रिकोदण्डजयोन्नतस्य दरस्मितश्रीर्द्विरदास्य मातुः द्राघीयसीं वो वितनोतु भूतिं। प्रमथ्यमानामृतराशवीची प्रोद्गच्छदच्चाच्च तुषारकल्पाः युष्माकमिच्छां विदधत्वमोघं विघ्नेशमातुर्दरहासलेशाः। चन्द्रातपः कश्चन सम्प्रसन्नो महेशनेत्रातिथितर्पणो नः मनोभिलाषं सफलीकरोतु महेश्वरी हासलवप्रकाशः। वलक्षवक्षोजपटाञ्चलेन चलेन सार्धं कृतकेलयो नः पुरत्रयारातिकळत्रहास भासो निरासं विपदां क्रियासुः। भूयासुरायासहराणि तानि स्मितानि भूतेश मृगीदृशो नः येषां त्विषो बिभ्रति दिग्वधूटी गण्डेषु कर्पूरपरागलीलां। कुर्वन्तु कामं सफलं त्वदीयं कुल्याद्रिकन्या हसितानि तानि योषां मयूखैः क्रियते सिताद्रे रुदान्यवाटीषु नवो वसन्तः। आम्रेडितं भूषणचन्द्रभासां नासाविभूषा महसां द्विरुक्तिः पुरारिनारी स्मितकान्तयो मे पूर्णानि कुर्वन्तु समीहितानि। निर्माय विश्वालयमम्ब शर्वा स्वस्त्वया समं शिल्पविदासशिल्पी विहर्तुमिच्छन्नयिवोढुमैच्छन् नारीं भवन्तीं पुरुषो भवं स्वाम्। दिव्यं दुकूलं धवलं दधाना मेन्याफणीन्द्रोपमया लसन्ति प्रफुल्लराजीवविलोचना त्वं प्रपञ्चभर्तुर्नयनाव्यन्यहार्षीः। प्रत्यङ्गबन्धं ज्वलदुत्तमं ते भुजङ्गराजोपमवेणिरूपम् आत्मैकनिष्ठस्य च विश्वभर्तुः आराधयामास विलोचनानि। अभूस्त्वमाद्यस्य मनोमदाय स चापि ते प्रीतिपदं बभूव न केवलं वां सकलस्य चासीत् दाम्पत्यबन्धस्य तदम्बबीजम्। तवातिकान्ता नयनान्तवृत्तिः हासः पुरारेश्च नवेन्दुहारी उभौ विवाहोत्सवपूर्वरङ्गं निर्वर्तयामास तुरादिरामे। दातुं प्रभुः सान्त्वयितुं समर्थः कर्तुं क्षमस्तर्जयितुं च शक्तः संरक्षतान् मां तव सर्ववन्द्ये करस्तुषारां शुभृता गृहीतः। स्रष्टुं न शक्या परमे परैस्त्वं स चान्यया चिन्तयितुं न शक्यः त्वमेव सर्वस्य स एव तेऽम्ब दाम्पत्यमेवं युवमोऽस्तु सत्यम्। निजाद्वतः सेन्दुत इन्दुमन्यम् उत्पाद्यते शम्भुरदाद्वतंसं मूर्तामिवासौ शुभगात्रिरात्रिं प्राप्य त्वदीयां कबरीं चकासे। बभूविधागेन्द्रगृहे यदा त्वं सचेश्वरस्तत्र चकारवासं विलोकमानस्तव देवि विद्युत् पाञ्चालिकायाः कमनीयभावम्। सिद्धं स वां साधयितुं प्रवृत्तो योगं प्रदग्धो मदनश्च कल्पे वशीति कीर्तिं गिरिशस्य भर्तुं तुभ्यं त्वपर्णेति यशश्च कर्तुम्। घोरं तपश्चेद्रचितं त्वयापि
प्राग्रूपभर्तु समनुग्रहाय विहाय यत्नं क इहाखिलाम्बा सम्बद्धमप्यर्थमुपैतु जन्तुः ज्वलत्कपर्दो दहनाङ्कबालः कपालमालीकरिवृत्तिवासाः भुजङ्गभूषो बसिताङ्गरागः पुष्पेषु वैरी पुरुषाट्टहासः श्मशानवासी पुरुषस्त्रिशूली जहारते चेदनगाङ्गिचेतः दृष्टान्तमर्थोऽयमवापनैव प्रीतिर्बहिः कारणमाश्रितेति रूपं पुरारेरथवा तदेतत् सेयं च चेष्टा समयान्तरेषु कान्तः वपुः कान्तराश्च लीला त्वया समं केलितुम् एष धत्ते प्रहृष्टयक्षः समवेतसिद्धो नृत्यद्गणेन्द्रो विकसन्मुनीन्द्रः भूयोऽपि योगो युवयोर्हिमाद्रौ भभारमातर्महमद्वितीयम् महेशरस्त्वां परिनीयलेभे यावात्मजौ द्वावनगाङ्गिमुख्यौ एकस्तयोर्भ्राम्यति विश्वमत्तुं भूभृत्तटीराश्रयते बतान्यः सङ्कीर्त्ययन्त्यो जगतां जनन्याः कल्याणवार्तां कमनीयकीर्तेः इमाः प्रमोदाय सतां भवन्तु सन्दर्भशुद्धा उपजातयोनः। इति श्रीभगवान् महर्षिरमणान्ते मासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे पञ्चमस्तबकः।